उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं
भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु
ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि
मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं
नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम्
उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं
भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु
ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि
मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि मृत्युं नमामि अहम्। उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो
मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि अहम् उग्रवीरमहाविष्णु ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युं नमामि